सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कर्तव्यपरायणता। महादेव गोविंद रानडेवर्यः प्रसिद्धः समाजसेवकः, राष्ट्रीय कांग्रेस् संस्थायाः स्थापकसदस्येषु अन्यतमः च। उच्चन्यायालयस्य न्यायाधीशः अपि आसीत् सः। तदीयं नाम सर्वत्र ख्यातमासीत्। 1885 वर्षे कदाचित् पूणास्थेन केनचित् विद्यालयेन कार्यक्रमविशेषस्य मुख्यातिथित्वेन सः निमन्त्रितः आसीत्। जनसम्मर्दस्य निवारणाय कार्यक्रमव्यवस्थापकैः निर्णीतम् आसीत् यत् निमन्त्रणपत्रेण सह आगतवतामेव प्रवेशः अनुमन्यते इति। एतस्याः व्यवस्थायाः निर्वहणाय कश्चन स्वयंसेवकः नियुक्तः आसीत्। रानडेवर्यः यथासमयं सभामण्डपद्वारे उपस्थितः अभवत्। द्वारस्थः स्वयंसेवकः अवदत्, निमन्त्रणपत्रं दर्शताम् इति। अद्यतनस्य कार्यक्रमस्य मुख्यातिथिः महादेव रानडे नाम अहमेव इति अवदत् रानडेवर्यः। आर्य अभिवादये। प्रवेशावसरे निमन्त्रणपत्रं दर्शनीयम् इति तु कार्यक्रमनियमः। सः सर्वैः अपि पालनीयः एव इति विनयेन अवदत् सः स्वयंसेवकः। तावता द्वारसमीपे स्थितवन्तं रानडेवर्यं दृष्ट्वा स्वागतसमिति सदस्याः धावन्तः आगत्य तं नमस्कृत्य अन्तः नेतुम् उद्यताः। तदा सः स्वयंसेवकः अवदत्, नियमः रचितः भवद्भिः एव, सः एव भवद्भिः न पाल्यते यत् तत् उचितं न। तस्य स्वयंसेवकस्य कर्तव्यनिष्ठाम् अभिनन्दन् रानडेवर्यः अभिमानेन तस्य स्कन्धे हस्तं स्थापितवान्। तावता कश्चन व्यवस्थापकः कुतश्चित् एकं निमन्त्रणपत्रम् आनीय रानडेवर्यस्य हस्ते स्थापितवान्। ततः तत् प्रदर्श्य स्वागतसमितिसदस्यैः रानडेवर्यः सगौरवं नीतः वेदिकां प्रति। तस्य कर्तव्यनिष्ठस्य अनुशासनप्रियस्य स्वयंसेवकस्य नाम एव गोपालकृष्णगोखले इति। सः एव स्वातन्त्र्यसङ्ग्रामस्य नेतृत्वं वहन् महात्मनः गान्धेः राजनीतिगुरुः अपि आसीत्।